शिवानंद शुक्ल महाभागाः इदानीं भवद्भिः श्रूयन्ते न वा? अहं भवतां लाइव पटले समुपस्थितोऽस्मि। समयः इदानीं संजातः 3:00 अस्माभिः व्याख्यानं दातव्यमिति धिया इदानीं 3:00 जातं। मन्येऽहं भवन्तः सर्वेपि समागताः भवेयुः। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौशलेन्द्रस्य रामस्याकृष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। जयन्ती मंगलाकाली काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। अद्य सोमवासरः। काश्यां वासरस्यास्य महन् महत्वम्। अस्मिन् वासरे अस्मिन् दिने भगवान् विश्वनाथः अत्यन्तं तावत् प्रसीदति। अतः काशीपक्षतः अत्र संस्कृतसंवाद नामकं यत् आमुखपटलं, तस्मिन् पटले तस्मिन् समूहे सन्नद्धानां सर्वेषां सदस्यानां शिवानंद शुक्ल प्रभृतीनां अस्मत् शुभचिन्तकानां सर्वेषां विदुषां तपस्विनां विशेषतः संस्कृतशास्त्रे पारंपरिकशास्त्रे कृतभूरि परिश्रमाणां विदुषाम् अहं हृदयेन स्वागतं व्याहरामि। भवद्भ्यः सर्वेभ्यः धन्यवादम् अहं वितरामि। अद्य संस्कृत संवाद नामक आमुखपटले काचित् कार्यशाला आयोजिता अस्ति मया तावत् श्रूयते। तस्य पटलस्य संयोजकाः शिवानंद शुक्ल महाभागाः सन्ति। तेषां साहाय्येन, तेषां सहयोगेन, तेषां सतत प्रयासेन विदुषां व्याख्यानानि तैः सर्वैः आयोज्यन्ते। एतस्मिन् व्याख्यानक्रमे मदीयमपि व्याख्यानम् एभिः पटलसदस्यैः अत्र आयोजितम्। अतः विशेषतः अत्र सर्वेषां श्रोतॄणां ये अस्मिन् पटले श्रोतुकामनया अत्र समागताः सन्ति, तेषां सर्वेषां शुभचिन्तकानाम् अहं पौनः पुन्येन अभिनन्दनं करोमि एवञ्च स्वागतं वच्मि। अद्य संस्कृत संवाद पटले मम व्याख्यानस्य विषयः वृत्तिविचारः। तत्रापि मुख्यतया कार्यशालायाः विषयः वाक्यार्थविचारः एभिः शिवानंद प्रभृतिभिः विद्वद्भिः वाक्यार्थविचारः आयोजितः। सर्वेषु दर्शनेषु वाक्यार्थविषयिणी चर्चा भवेत्। अतएव एतस्मिन् क्रमे शाब्दिक सिद्धान्ते वाक्यार्थस्य अंतर्भूतानि यानि तत्वानि सन्ति, पदपदार्थयोः सम्बन्धः कः, तत्रापि वृत्ति सामान्य परिचयः कः, एवं भूताः ये अवान्तर विषयाः सन्ति, तान् विषयान् गृहीत्वा एते सर्वेपि पटल सदस्याः सन्नद्धाः सन्ति। तेषां साहाय्येन अहमपि तत्र वृत्ति सामान्य विषयं गृहीत्वा अत्र भवतां समक्षं व्याख्यानाय व्याख्यानं प्रदातुम् अहमत्र
उपस्थितोऽस्मि। तत्र सर्वप्रथमं श्रीमतां पुरतः एवं तावद् उपस्थानः एवं तावद् मन्यते अगृहीत शक्तिकः अस्ति कश्चित् पुरुषः तदा तस्य पुरुषस्य तत्तत् शब्द प्रयोज्य शाब्दबोधः न भवति। तस्मात् अवश्यम एवं सर्वैः शाब्दिकैः एवं तावत् अभ्युपेयं यत् अवश्यम अस्ति काचिद् वृत्तिः यया वृत्त्या एवंच वृत्ति ज्ञानेन तस्य पुरुषस्य वृत्ति ज्ञातस्य पुरुषस्य अवश्यम तत्तत् शब्दजन्यः तत्तत् शब्द प्रयोज्यः शाब्दबोधः अवश्यम भवति। अतएव नागेश भट्टः मंजूषायां वृत्ति निरूपणात् प्रागेव शब्दस्य निरूपण प्रसंगे तैः सर्वप्रथमम् उद्घोषितं यत् नहि अगृहीत पुरुषस्य शाब्दबोधो भवति। अतः एवंच अग्रे कथयति एकं वाक्यं नागेश भट्टः यत् गुणः इत्युक्ते मधुरत्वं न हि प्रकारतया गम्यते। गुणः इत्युक्ते मधुरत्वं प्रकारतया न गम्यते इति अन्येन व्यञ्जनम् इति सूत्रस्थं भाष्यं वर्तते। अन्येन व्यञ्जनम् इत्याकारकं यत् सूत्रं तस्मिन् सूत्रे भाष्ये भाष्यकृता गुणः इत्युक्ते प्रकारतया कः पदार्थः भासते तदा भगवान् भाष्यकारः निषेधति गुणः इत्युक्ते मधुरत्वं प्रकारतया न गम्यते। कथं न गम्यते मधुरत्वं प्रकारतया? अतएव न गम्यते यतो हि गुणपदेन गुणत्वं प्रकारतया गम्यते। यथा घट इत्युक्ते घटत्वं प्रकारतया गम्यते पटत्वं प्रकारतया न गम्यते। तत्र का वाचो युक्तिः? तत्र इयमेव वाचो युक्तिः यत् घटपदं घटत्वावच्छिन्ने सक्तम् एतादृशं वृत्तिज्ञानं यस्य पुरुषस्य वर्तते तस्य पुरुषस्य कृते घट इत्युक्ते घटत्वमेव प्रकारतया तावत् भासमानो भवति। एवंच तत्र यथा घट इत्युक्ते घटत्वावच्छिन्ने घटत्वावच्छिन्न छिन्नार्थ निरूपिता वृत्तिः कैश्चित् पुरुषैः अधिगृहीता तस्य पुरुषस्य कृते घट इत्युक्ते तावद् घटत्वमेव प्रकारतया भासमानं भवति। यथा न हि पटत्वं तत्र प्रकारतया भासमानं कथमिति घटपदं यद्धर्मावच्छिन्ने सक्तं घटपदेन तद्धर्मावच्छिन्नस्य पदार्थस्य उपस्थितिः तद्धर्मावच्छिन्न प्रकारक बोधः इति एष नियमः तावत् सर्वत्र प्रथितो वर्तते। अतएव गुण इत्युक्ते नागेशः कथयति भाष्यं गृहीत्वा गुण इत्युक्ते मधुरत्वं प्रकारतया न गम्यते यतो हि गुणपदं गुणत्वावच्छिन्ने सक्तं वर्तते न हि मधुरत्वावच्छिन्ने सक्तम्। अतएव गुणः इत्युक्ते मधुरत्वं न गम्यते अपितु गुणत्वं गम्यते। अतः गुणपदं यदि गुणत्वावच्छिन्ने सक्तं वर्तते तर्हि गुण इत्युक्ते गुणत्वावच्छिन्नस्य गुणत्वविशिष्टस्य गुणस्य शाब्दबोधः गुणशब्देन जायते। अतः मधुरत्वं न प्रकारतया गम्यते। तत्र मधुरत्वावच्छिन्ने गुणपदस्य वृत्तिज्ञानाभावात् मधुरत्वावच्छिन्ने वृत्तेरभावात् यदि गुणपदं मधुरत्वविशिष्टे गुणे सक्तं स्यात् यदि गुणपदस्य मधुरत्वविशिष्टे गुणे शक्तिः स्यात् गुणपदस्य मधुरत्वविशिष्टे गुणे वृत्तिः स्यात् तर्हि अवश्यं तया वृत्त्या गुणपदेन मधुरत्वम् अवश्यं गम्येत। एतावत् भाष्य प्रामाण्येन नागेशोद्घोषित सिद्धान्तेन अवश्यम अस्माभिः सर्वैः शाब्दिकैः एवं अभ्युपेयते यत् अवश्यं काचित् वृत्तिः वर्तते यया वृत्त्या स एव धर्मः आगच्छति यस्मिन् धर्मे तस्य शब्दस्य वृत्तिः वर्तते। तर्हि अवश्यं काचित् वृत्तिः पदपदार्थयोर्मध्ये विशेष विशेषणीभूतः यः पदार्थः तयोर्मध्ये अवश्यं कश्चित् संसर्गः वृत्तिः यया वृत्त्या अयं प्रकारः अयं विशेषः एवं भूतः तावत् एवं भूता पदार्थोपस्थितिः एवं भूतश्च बोधः भवति। अयं च बोधः सार्वजनीनः तर्हि अवश्यं सर्वैः अभ्युपेयते काचित् वृत्तिः तावत् अर्थे वर्तते पदे वर्तते।
तर्हि यदि पदे वृत्तिः वर्तते, अर्थनिरूपिता वृत्तिः पदे वर्तते, अन्यथा एवं न स्यात्, तर्हि वृत्तिः इति का वर्तते, का नाम वृत्तिः इति अवश्यम अस्माभिः स्वसिद्धान्तानुसारं स्वशास्त्रवासनानुसारं, यतो हि तत्तच्छास्त्रवासनावतां विदुषां वृत्तिविषये विभिन्नानि विभिन्नानि मतानि सन्ति, किन्तु शाब्दिक आचार्याणां व्याकरणशास्त्रजन्य वासनावतां विदुषां शाब्दिकानां वृत्तिविषये कीदृशी व्युत्पत्तिः, कीदृशी च भावना, कीदृशी च वासना, अतः अवश्यं वैयाकरणाभिमत वृत्तिस्वरूपम् अस्माभिः तावत् इदानीम् उपस्थाप्य, अतः सर्वप्रथमम् अहं वृत्तिविषये एवं वक्तुम् इच्छामि यद् भगवान् भाष्यकारः वृत्तिविषये किं वदति, वृत्तिस्वरूपं स्वीकरोति न वा, यतो हि अस्माकं वैयाकरणानां कृते भाष्यकाराः सर्वतोभावेन प्रमाणभूताः आचार्याः, तद्विरुद्धं न कोऽपि एवं वक्तुं शक्नोति। स्वयं नागेशभट्टः भाष्य विरुद्धं न स्यात्, तस्मात् बिभेति भाष्यात्। अतः अवश्यं तावद् भाष्ये वृत्तिस्वरूप विषये वृत्तिः अस्ति न वा, अस्ति चेत् तदा क्वास्ति, कयोर्मध्ये अस्ति, सा च वृत्तिः का, एतत् सर्वं भाष्ये आगतं सिद्ध आगतं तत्त्वं न वा, वृत्तिस्वरूपम् आगतं न वा, एतस्मिन् विषये सर्वप्रथमम् अहं भाष्यम् उपस्थापयामि। तत्र हलोनन्तराः संयोगः एतत् सूत्रं वर्तते। एतस्मिन् सूत्रे हलोनन्तराः संयोगः इत्यस्मिन् सूत्रे संयोग संज्ञा विधायके एतस्मिन् सूत्रे भगवान् भाष्यकारः अत्र ब्रूते। भगवान् भाष्यकारः कथयति बहुवर्थकः ग्राम शब्दः अस्ति शाला समुदाये वर्तते। एतावत् भाष्यं ससीमके सारण्यके अयं ग्राम शब्दः बहुवर्थकः अस्ति शाला समुदाये वर्तते। एतावत् भाष्यं हलोनन्तरः संयोगः इत्यस्मिन् सूत्रे आगतं वर्तते। यदि इदं भाष्यम् आगतं वर्तते तर्हि अस्य भाष्यस्य तात्पर्यं किम्? यतो हि बहुवर्थकः ग्राम शब्दः अस्ति शाला समुदाये वर्तते, तर्हि अत्र अस्ति पदोपादानमपि वर्तते, वर्तते पदोपादानमपि वर्तते। अस्मिन् भाष्ये अस्ति इत्याकारकमपि पदमागतं, वर्तते इत्याकारकमपि पदमागतम्। अस्ति पदस्य यो हि अर्थः, वर्तते इति पदस्य स एव अर्थः। उभयोः समानार्थकत्वेन एकेन एकस्य गतार्थत्वं कथं वर्तते इति पदोपादानं बहुवर्थकः ग्राम शब्दः शाला समुदाये अस्ति इति वाक्येनैव एतद् अस्ति इति एकेन पदेनैव वाक्यस्य आकांक्षा समाप्ता भविष्यति। किमर्थं तत्र पुनः अस्ति समानार्थकं पदं वर्तते इत्यस्य उपादानं कथं भाष्यकृता कृतम् इति सन्देहः वारं वारं तस्मिन् भाष्ये आगच्छति। तत्र तादृशं सन्देहं मनसि कृत्य वैयाकरण शिरोमणिः कैयटः प्रदीपटीकायां किं लिखति अत्र विषये। तर्हि वैयाकरण शिरोमणिः कैयटः आचार्य कैयटः हलोनन्तरः संयोगः इत्यस्मिन् सूत्रव्याख्या अवसरे महाभाष्यकारस्य प्रतीकमाश्रित्य कैयटः अत्र वदति वर्तते इति पदम् इति प्रतीकम् आश्रित्य बहुवर्थकः ग्राम शब्दः अस्ति शाला समुदाये वर्तते। एतस्मिन् वाक्ये भाष्ये वर्तते इति प्रतीकमाश्रित्य कैयटः अत्र लिखति। कैयटस्तावद् वदति यत् वर्तते इत्यत्र लडर्थः अविवक्षितः, धात्वर्थः विवक्षितः इति कैयटस्य वाक्यं। भवन्तः सावधानेन शृण्वन्तु। कैयटः अत्र ब्रूते लडर्थः अविवक्षितः। लडर्थः वर्तते इत्यत्र लट्लकारः, यः लट्लकारः तस्य लकारस्य यो हि अर्थः सः अर्थः अविवक्षितः, यतो हि लकारः कर्तरि आगतः, लकारः वर्तमाने आगतः। तर्हि वर्तमानकालस्य किञ्च लकारस्थाने जायमानः ति प्रत्ययः तस्य यः अर्थः कर्ता तस्य सर्वथा अविवक्षितत्वं। केवलं वर्तते इति प्रत्ययः केवलं पदसाधुत्वार्थकः ति प्रत्ययः, तस्य ति प्रत्ययस्य अत्र सन्दर्भे
कश्चिदपि अर्थः विवक्षितः नास्ति। अविवक्षितः भाष्यकारस्य वक्तुः भाष्यकारस्य वर्तते घटकति प्रत्यय विषये किमपि तात्पर्यं नास्ति। अतः वक्तुः तात्पर्येच्छा विषयत्वात् वक्तुः तात्पर्य विषयत्वाभावात् अत्र लडर्थः अविवक्षितः इति कैयटस्य आशयः, कैयटस्य हार्दः। किन्तु अग्रे कैयटः वदति यदि लडर्थः अविवक्षितः तर्हि विवक्षितः कः? तदा कैयटः वदति विवक्षितः धात्वर्थः। यदि धात्वर्थः विवक्षितः तर्हि धात्वर्थः कः? तदा कैयटः वदति वृत्तुवर्तने वर्तनं वृत्तिः इति कैयटेन तत्र तादृशं भाष्यम् आश्रित्य कैयटेन यदुक्तं धात्वर्थः विवक्षितः व्रतुवर्तनेति धातुः, धात्वर्थः वर्तनं, वर्तनं नाम वृत्तिः, तर्हि वर्तते इत्यस्य अर्थः वृत्तिः इति कैयटेन तत्र निगदितं वर्तते। तस्मात् बहुवर्थकस्य ग्राम शब्दस्य शाला समुदाये अर्थे वृत्तिः अस्ति इति वाक्यस्य अर्थः। तदा वर्तते इत्यस्य अस्ति इत्यस्य सामंजस्यम् आगच्छति। शाला बहुवर्थकः यः ग्राम शब्दः तस्य शाला समुदाये वर्तनं वर्तते इत्यस्य अर्थः वृत्तिः, लडर्थः अविवक्षितः। तस्मात् शाला समुदाये बहुवर्थकस्य ग्राम शब्दस्य शाला समुदाये वृत्तिः अस्ति। तर्हि वृत्तिः अस्ति इति भाष्योक्त्या अवश्यम् अस्माभिः वैयाकरणैः एवम् अभ्युपेयं स्वीकर्तव्यं यत् शाला समुदाय रूपः यः अर्थः तदर्थ निरूपिता वृत्तिः बहुवर्थके ग्राम शब्दे वर्तते इति अस्ति। यदि ग्राम शब्दे शाला बहुवर्थ निरूपिता वृत्तिः ग्राम शब्दे वर्तते तर्हि सा च वृत्तिः का? एतादृश्याः वृत्तेः स्वरूपं तत्र कैयटेन किमपि निगदितं, केवलम् एवमेव तत्र कैयटेन उक्तं यत् ग्राम शब्दे बहुवर्थकः यः ग्राम शब्दः तस्मिन् ग्राम शब्दे वृत्तिः अस्ति। पदार्थ शाला समुदायार्थ विषयिणी समुदायार्थ निरूपिता च वृत्तिः अस्ति बहुवर्थके ग्राम शब्दे। एतावत् भाष्यद्वारा इदं निश्चितं भवति अवश्यं पदे पदनिष्ठा वृत्तिः अवश्यम् अस्ति, शब्दनिष्ठा वृत्तिः अवश्यम् अस्ति। एवंच शब्दनिष्ठा वृत्तिः यदि अवश्यम् अस्ति तर्हि सा च वृत्तिः का? अत्र विचारः अस्माभिः कर्तव्यः। तर्हि वृत्तिः का अत्र विषये बहूनां दार्शनिकानां तत्र विभिन्नानि मतानि सन्ति। किन्तु सर्वेषां मतानां वृत्तिविषये सर्वेषां मतानाम् इदानीं विवेचनं कर्तुम् अशक्यं। केवलं व्याकरणविषये वृत्तेः सामान्यस्य वृत्तेः सामान्याया वृत्तिः तस्याः स्वरूपं किम् एतस्मिन् विषये व्याकरणं किं वदति अत्र अस्माभिः उच्यते। तर्हि वृत्तिस्वरूपविषये सर्वप्रथमं गुरुपरम्परायाम् अस्माभिः किम् अधिगतं? यदा अध्ययनक्रमे अहमासं किञ्च अध्यापनक्रमे यदा अहमासं तस्मिन् क्रमे सामान्यवृत्तिविषये अस्माभिः गुरुचरणैः पंडितप्रवरैः राममनोहरमिश्र महाभागैः येषां सानिध्ये समग्रं दर्शनम् एवं परिष्कारशास्त्रं दर्शनशास्त्रम् एवं च प्रक्रियाशास्त्रं तर्हि व्याकरणसम्बन्धि शास्त्रत्रयस्य सम्यक्तया अध्ययनं च येषां सन्निधौ मया विहितं तैः गुरुवर्यैः वृत्तिविषये किम् उक्तं सर्वप्रथमम् इदम् अस्माभिः स्वीकार्यं। तर्हि गुरुचरणैः उच्यते स्म, वदन्ति स्म गुरुचरणाः तस्मिन् काले। ते अकथयन् शाब्दबोधोपैक पदपदार्थयोः यः सम्बन्धः शाब्दबोधोपैकः पदपदार्थयोः सम्बन्धविशेषः वृत्तिः इति गुरुचरणानां वाक्यं। शाब्दबोधोपैकः औपैकः इत्यत्र शाब्दबोध उपायभूतः शाब्दबोधकारणीभूतः। औपैकः इत्यस्य अर्थः शाब्दबोधकारणीभूतः यः पदपदार्थसम्बन्धविशेषः स एव सम्बन्धविशेषः वृत्तिः इति गुरुचरणानाम् अभिप्रायः। किन्तु एतल्लक्षणनिरूपणे विशेषतः तेषां कथनमासीत् यत् शाब्दबोधोपैकत्वं यत् सम्बन्धे विशेषणमागतं पदपदार्थयोर्सम्बन्धः वृत्तिः
इति सामान्यम् इदं लक्षणं वृत्तेः, किन्तु तत्र शाब्दबोधोपैकत्वं कथं तावद् विशेषणं दीयते। यदि शाब्दबोधोपैकत्वविशेषणं वृत्तौ अस्माभिः दीयते तदा तत्र अन्योन्याश्रयदोषः इति गुरुचरणानाम् आशयः आसीत्। स च अन्योन्याश्रयदोषः वृत्तिलक्षणे कथम् आगच्छति इति अहं भवतां पुरतः गुरुचरणोक्त सिद्धान्तम् उपस्थापयितुम् अहम् ईहे। तत्र शाब्दबोधोपैकः इत्यस्य विशेषणीभूतस्य पदस्य अर्थः शाब्दबोधकारणीभूतः। यतो हि सम्बन्धः पदपदार्थयोः सम्बन्धः वृत्तिः, स च सम्बन्धः शाब्दबोधे अवश्यं तावत् कारणं वर्तते। यतो हि प्रमाणानां प्रमेय असम्बद्धानां प्रमाणानां शाब्दबोधजनकत्वम् अस्त्येव नहि। अयं सिद्धान्तः प्रमेय असम्बद्धानां यानि प्रमाणानि प्रमेय असम्बद्धानि सन्ति तानि प्रमाणानि बोधजनकत्वेन प्रथितानि इति वक्तुम् अशक्यम्। अतः अतएव नागेशभट्टः मंजूषायाम् अत्र वदति प्रमेय असम्बद्धानां प्रमाणानां बोधजनकत्वं दुस्सहः। न हि प्रमाणं प्रमेय असम्बद्धं प्रमाणं बोधजनकं भवति। अतः अवश्यं प्रमेय संबद्धं पदार्थ संबद्धं पदं पदार्थ संबद्धं च शब्द प्रमाणम एव अर्थ विषयकं बोधं जनयति। अतः अवश्यं कश्चन संबंधः। यदि संबंधः न स्यात् तर्हि पदार्थेन साकम् अयम् इदं प्रमाणं सर्वथा असंबद्धं स्यात्। यदि असंबद्धं स्यात् तर्हि असंबद्धं पदम् अर्थेन साकम् असंबद्धं पदं न हि अर्थविषयकं बोधं जनयितुं तावत् समर्थं भवति पदम्। अतः अवश्यं पदपदार्थयोः मध्ये यस्य अर्थस्य उपस्थितिः तदर्थेन साकं पदस्य अवश्यं कश्चन सम्बन्धः स्वीकार्यः, येन प्रमेयसम्बद्धः शब्दः स्यात्। प्रमेयसम्बद्धेन शब्देनैव अर्थं बोधयितुं शक्यते। अतः अवश्यं तावत् कश्चन सम्बन्धः पदपदार्थयोर्मध्ये अस्माभिः स्वीकार्यः। तर्हि पदपदार्थयोर्मध्ये यः संसर्गः सम्बन्धविशेषः सा एव वृत्तिः इत्युच्यते। तदा कथं शाब्दबोधोपैकत्वं सम्बन्धे विशेषणं दत्तं वर्तते। तदा गुरुचरणैरुक्तमासीत् शाब्दबोधोपैकः यदि एवं भूतं विशेषणं दीयते कुत्र सम्बन्धविशेषे अयं सम्बन्धः शाब्दबोधोपैकः शाब्दबोधकारणीभूतः तर्हि शाब्दबोध कारणीभूतः तर्हि पदपदार्थयोः पदसम्बन्धी या पदार्थः तस्य पदार्थविषयकः यः शाब्दबोधः तादृश शाब्दबोधकारणत्वगृहे वृत्तिग्रहम् अपेक्षितम् एवञ्च वृत्तिग्रहे शाब्दबोधकारणग्रहः अपेक्षितः। अतः एकस्य ज्ञाने अपरस्य ज्ञानम् आकाङ्क्षितं चेत् आश्रितं चेत् तदा अन्योन्याश्रयदोषः। शाब्दबोध कारणत्वग्रहे वृत्तिग्रहे शाब्दबोध कारणत्वग्रह। अतः ज्ञाने अन्योन्याश्रय दोषः। अतः अन्योन्याश्रय दोष भिया यत्र कुत्रापि टीकासु शाब्दबोधोपैकत्वं वृत्तिलक्षणे दत्तं वर्तते तत्तु उपलक्षणं न तावद् विशेषणं। यदि विशेषणं स्यात् तदा अवश्यम् अन्योन्याश्रय दोषः आगमिष्यति। अतएव क्वचित् टीकासु गुरुचरणैरुक्तं अनेकासु टीकासु केवलं पदपदार्थयोः सम्बन्धविशेषः वृत्तिः इत्येव उक्तम् आसीत्। क्वचिच्च अतः शाब्दबोधोपैकविशेषणं नास्ति। सम्बन्धविशेषे शाब्दबोधोपैकत्वं विशेषणं नास्ति, अपितु शाब्दबोधोपैकत्वम् उपलक्षणम्। उपलक्षणं यद् भवति तज् ज्ञानं किमपि ज्ञानं प्रति तावद् आश्रितं न भवति। यथा एतत् संज्ञा फलभूतत्वं विभक्तौ उपलक्षणम् अतएव नान्योन्याश्रयः तत्र नैव गच्छामि परिष्कारे शास्त्रार्थे वा। किन्तु अत्र उपलक्षणज्ञानं तद्ज्ञानाधीनं नास्ति। अतः इदम् उपलक्षणं वर्तते। उपलक्षणतया शाब्दबोधोपैकत्वोपलक्षितः कश्चन पदपदार्थयोर्सम्बन्धविशेषः वृत्तिः एतावद् यदि उच्यते तदा काचित् क्षतिः नास्ति। किन्तु सभापति शर्मोपाध्याय महाभागाः रत्नप्रभा टीकायां मंजूषायाः रत्नप्रभा नाम की टीका वर्तते। तस्यां टीकायां सभापति शर्मोपाध्यायः अत्र किं वदति
सः कथयति वृत्तिपदव्यवहार्यत्वम् एव वृत्तित्वं, वृत्तिपदव्यवहार्यत्वं वृत्तित्वं। तर्हि सर्वप्रथमं सभापतिसर्वोपाध्याय महाभागेन सामान्यायाः वृत्तेः यत् स्वरूपं सभापतिसर्वोपाध्याय महाभागेन निगदितं तन्मतं न तावत् समीचीनम् इति अध्ययनकाले अस्माभिः अधीतमासीत्, गुरुचरणैरुक्तमासीत्। वृद्धि यथा इदं वृत्तिपदव्यवहार्यत्वं, तर्हि वृद्धिपदव्यवहार्यत्वं वृत्तिसामान्यस्य लक्षणं स्यात्, तदा अत्रापि दोषः। यतोहि लक्षणस्य प्रयोजनं किं? किमर्थं कस्यचित् वस्तुनः लक्षणम् अस्माभिः सम्पाद्यते? यदि पृथिव्याः लक्षणं क्रियते तदा किमर्थं क्रियते? किं प्रयोजनं तत्तल्लक्षणस्य? तदा व्यवहारज्ञानमेव लक्षणस्य प्रयोजनं। व्यावृत्तिर्व्यवहारो वा, अतएव उक्तं वर्तते व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनं। लक्षणस्य प्रयोजनद्वयं भवति, व्यावृत्तिः आहोस्यत् व्यवहारः, व्यवहारज्ञानं। तर्हि यदि व्यवहारघटितं लक्षणं स्यात् वृत्तिपदव्यवहार्यत्वमेव वृत्तित्वं, यदि इदं लक्षणं व्यवहारघटितं लक्षणं स्यात् तर्हि वृत्तिज्ञाने व्यवहारज्ञानं, व्यवहारज्ञाने वृत्तिज्ञानम्, अत्रापि अन्योन्याश्रयः। अतः व्यवहारघटितं वृत्तिपदव्यवहार्यत्वं जल्लक्षणं सभापतिसर्वोपाध्यायेन कृतं, तदपि वृत्तेः सामान्यं जल्लक्षणं, तदपि समीचीनं नास्ति। अतएव स्वयमेव अग्रे टीकायां सभापतिसर्वोपाध्यायः वदति यत् पदपदार्थयोः पदपदार्थित्युभयोः यः संसर्गः सम्बन्धविशेषः सा एव वृत्तिः एवमेव लक्षणं तैः उच्यते। एतावता निश्चितं जातं शाब्दबोधोपैकत्वोपलक्षित पदपदार्थयोः सम्बन्धविशेषः यः सा एव वृत्तिः इति वृत्तेः सामान्यस्य लक्षणम् अत्र निगदितं वर्तते। एवञ्च न्यायसिद्धान्ते वृत्तेः विशालतमं लक्षणम् आगतं वर्तते। तल्लक्षणम् इदानीं नाहं वच्मि, यतोहि यदि तत्र तद्दर्शने अहं गमिष्यामि तर्हि तस्मिन्नेव दर्शने समयस्य समाप्तिर्भविष्यति। अतः न्यायदर्शने वृत्तेः सामान्यस्वरूपं किं तस्मिन् विषये शक्तिवादे हरिभट्टाचार्येण शक्तिवादटीकायां विशालतमं वृत्तेः सामान्यलक्षणं तैर्निगदितं न्यायशास्त्रानुसारेण, किन्तु तल्लक्षणं किं? कदाचित् दिल्ल्याम् अहं तस्मिन् विषये तावद् उक्तवान् आसं। तस्मिन् काले एकदा वृत्तिसामान्य विषये तत्र एका संगोष्ठी लाल बहादुर राष्ट्रीय विद्यापीठे कदाचित् आसीत्। तदानीं वाचस्पति उपाध्यायाः कुलपतयः बभूवुः। तस्मिन् काले काशीतः अहमेव गतवान् आसं। तत्सन्दर्भे वृत्तिविषये मया बहु उक्तमासीत्। तत्र न्यायशास्त्रे वृत्तेः किं स्वरूपम् एतस्मिन् विषये एकस्मिन् दिने तत्र बृहती चर्चा अस्माभिः सर्वैः कृता आसीत्। तत्र नैव गच्छामि, समयः नास्ति। अतः न्यायसिद्धान्तानुसारं वृत्तिस्वरूपं किं? कदाचित् समयः आगमिष्यति, वदिष्यामि, अत्र तत्र न गच्छामि। इदानीं निश्चितं जातं यद् वैयाकरणानां मते पदपदार्थयोः शाब्दबोध औपैकत्वोपलक्षितः पदपदार्थयोः सम्बन्धविशेषः यः सा एव वृत्तिः इति वृत्तेः सामान्यलक्षणम् इदानीं जातं। किन्तु एतद् वृत्तेः स्वरूपं निरूप्य, यतोहि सामान्य भेद निरूपणात् पूर्वं लक्षणं निरूपणम् अनिवार्यं भवति। यदि कश्चित् भेदं निरूपयति लक्षणं तस्य न निरूपयति तदा तत् भेद निरूपणं सर्वथा असङ्गतं भवति। यदि कश्चित् एवं वदेत् पृथिवी द्विविधा नित्या नित्या, किन्तु पृथिव्याः लक्षणं न वदेत् तदा तत् भेद निरूपणं सर्वथा समीचीनं न भविष्यति। अतः भेद निरूपणात् पूर्वं लक्षणं निरूपणीयं, तदनन्तरं तस्य भेदः निरूपणीयः इति सिद्धान्तः सर्वेषां दार्शनिकानाम्। अतः इदानीं वृत्तेः सामान्यस्वरूपं सामान्यलक्षणं निरूप्य सा च वृत्तिः का? अतएव नागेशः मञ्जूषायां वारं वारम् इदं कथयति, सा च वृत्तिः त्रिधा इति भेदं निरूपयति। सा च वृत्तिः त्रिधा इति। तर्हि सा च वृत्तिः यस्याः वृत्तेः स्वरूपम् अस्माभिः निगदितं पदपदार्थयोर्सम्बन्धविशेषा वृत्तिः
इदं स्वरूपं वृत्ते अत्यंतं प्रथितम् अत्यंतं प्रसिद्धं यदा कस्यचित् वस्तुनः लक्षणम् अत्यंतं प्रसिद्धं भवति तदा तस्य लक्षण तस्य स्वरूपस्य लक्षणस्य निरूपणम् अनिवार्यं न भवति। अतएव मंजूषायां सा च वृत्तिः त्रिधा एतस्मादेव ग्रन्थस्य आरम्भः न तावद् वृत्तेः सामान्य स्वरूपं नागेश भट्टेन क्वचित् मंजूषायां या प्राचीनाचार्यैः क्वचित् वृत्तेः स्वरूपं न निगदितमिति। वृत्तेः सामान्य स्वरूपं किन्तु भेद निरूपणात् पूर्वं लक्षणं निरूपणीयं कथं न तैः आचार्यैः निरूपितम् अत्यन्तं तावत् वृत्तेः स्वरूपं प्रसिद्धं वर्तते। अतः प्रसिद्धे सत्त्वात् यह पदार्थ यह लक्षणम अत्यंतं प्रथितं प्रसिद्धं तस्य निरूपणम आवश्यकं न भवति। यदि गंधवती पृथिवी इदं लक्षणम अत्यंतं प्रसिद्धं स्यात् तदा गंधवती पृथिवी इति कथनस्य आवश्यकता नासीत्, केवलं पृथिवी द्विविधा एवं वक्तुं शक्यते। यथा सामर्थ्यं द्विविधं व्यपेक्षा लक्षणम् एकार्थी भाव लक्षणं च न तावत् सामर्थ्यस्य स्वरूपं निगदितं वर्तते अत्यंतं प्रसिद्धत्वात्। यथा तत्त्वबोधिनी टीकायां बालमनोरमायां शेखर ग्रंथे सर्वेष्वपि ग्रंथेषु एवमेव आगच्छति सामर्थ्यं द्विविधं भेदः आगच्छति तस्य स्वरूपं नागच्छति। तो यस्य वस्तुनः स्वरूपम् अत्यन्तं प्रसिद्धं प्रथितं तस्य स्वरूपस्य निरूपणम् आवश्यकं नास्ति इति धियैव इति बुद्ध्यैव नागेशः वृत्तिलक्षणं नैव निरूपितवान् अपितु वृत्तिभेदाः कियन्तः वृत्तिभेदाः सन्ति इति आदौ तावत् ग्रन्थे सः निरूपयति। सः कथयति वृत्तिस्तावत् त्रिधा भवति। यदि त्रिधा वृत्तिः तर्हि का च वृत्तिः? त्रिधा सर्वप्रथमं शक्तिः लक्षणा व्यञ्जना इति नागेशस्य इयम् उक्तिः। नागेशः कथयति वृत्तिः पदपदार्थ संबंध विशेषभूता या वृत्तिः सा वृत्तिः त्रिधा इति। शक्तिः लक्षणा व्यंजना इति वृत्तिस्तावत् त्रिधा भवति। सर्वप्रथमं किमपि अवशिष्टं जातम् अस्मिन् सन्दर्भे तत् सन्दर्भम् अहं भवतां पुरतः इदानीं कथयामि। वृत्ति सामान्य लक्षणे यद् मया प्रमाणम् उपन्यस्तम् एवञ्च वृत्तिः का हलोनन्तरः संयोगः इति सूत्रस्य भाष्योपन्यासः अस्माभिः कृतः। एवञ्च वृत्तेः कारणविषये अपि तावत् भाष्यप्रमाणम् अस्माभिः उपन्यस्तं। किन्तु अर्थनिरूपिता पदनिष्ठा या वृत्तिः पदपदार्थसम्बन्धविशेषा वृत्तिः सा वृत्तिः सिद्धे शब्दार्थसम्बन्धे इति वार्तिकेऽपि नागेशेन उद्योतटीकायां कैयटेन प्रदीपटीकायां बहु तावत् प्रपञ्चितं वर्तते। बहुधा प्रपञ्चितम् उभाभ्याम् आचार्याभ्यां। तदपि भाष्यं संक्षेपेण अहम उपस्थापयामि। भवन्तः तद्भाष्यम् अवलोकयन्तु। अत्यन्तं प्रसिद्धं भाष्यं वर्तते। सिद्धे शब्दार्थ संबंधे सिद्धे शब्दार्थ संबंधे इति वार्तिकं वर्तते। शब्दार्थ संबंधे इति वार्तिकं तर्हि शब्दार्थ संबंधे इत्यत्र समास निरूपण प्रसंगे कैयटः वदति अत्र समाहारद्वन्द्वः। कथं समाहारद्वन्द्वः? किमर्थं समाहारद्वन्द्वः? समाहारद्वन्द्वः अतएव स्थिति यत् पदस्य पदार्थेन साकम् अत्यंत विश्लेषा भावं द्योतयितुं समाहारद्वन्द्वः इति नागेशस्य वाक्यं। नागेशः उद्योतटीकायां वदति कैयट प्रतीकमाश्रित्य। कैयटः कथयति प्रदीपे शब्दस्य अर्थस्य सम्बन्धश्च एतेषां मध्ये व्यवधानम् आगतमासीत्। तर्हि सिद्धे शब्दार्थ सम्बन्धे इति सूत्रविषये सिद्धे शब्दार्थ सम्बन्धे इति वार्तिक विषय शब्दश्च अर्थश्च सम्बन्धश्च एतेषां समाहारः शब्दार्थ सम्बन्धं तस्मिन् शब्दार्थ सम्बन्धे अत्र समाहारद्वन्द्वः इति कैयटस्तावत् वदति। कैयट प्रतीकमाश्रित्य नागेशः वदति कथं समाहारद्वन्द्वः तस्य किं प्रयोजनं? तदा नागेशः कथयति पदस्य पदार्थेन साकं सर्वथा विश्लेषाभावः पदार्थेन साकं पदस्य अत्यन्तम् अविश्लेषः अविभागः इति द्योतयितुम् एव अत्र समाहारद्वन्द्वः। तर्हि पदपदार्थयोर्मध्ये अत्यन्तम् अविश्लेषः विश्लेषः नास्ति। पदस्य पदार्थेन साकम् अविश्लेषः विभागः नास्ति। तर्हि यदि अविभागः वागर्थाभिः संप्रक्तौ
गिरा रथ जल बीज एतद रीत्या कह्यति भिन्न न भिन्न एतस्य सर्वमपि तात्पर्यम उद्योत टीकायां प्रदीपे चागतम वर्तते। कह्यति भिन्न न भिन्न पदस्य पदार्थेन साकं पदार्थस्य पदेन साकं कह्यति भिन्न न भिन्न इति सिद्धान्तः वर्तते। केवल कथने भेदः वास्तविक रूपेण भेदः नास्ति। तर्हि समहारद्वन्द्वस्य प्रतीकमाश्रित्य अत्यन्तं विश्लेषाभावं द्योतयितुम् अत्र समहारद्वन्द्वः इति नागेशोक्तिः। तदनन्तरं नागेशः कथयति यदि अविश्लेषः तर्हि अनयोर्मध्ये सम्बन्धः कः, अनयोर्मध्ये कः सम्बन्धः। तर्हि नागेशः उद्योतटीकायां वदति अनयोर्मध्ये सम्बन्धः तादात्म्यमिति। तादात्म्यमेव शक्तिः पदपदार्थयोर्मध्ये इति नागेशस्य वाक्यम्। अत्र नागेशः सम्बन्धः कः, पदपदार्थयोर्मध्ये सम्बन्धः कः, तदा कथयति तादात्म्यं। तादात्म्यं सम्बन्धः सा एव शक्तिः सा च वृत्तिः, सा एव वृत्तिः। यदि सम्बन्ध सामान्यं वर्तते तर्हि सम्बन्ध सामान्यं तावत् तादात्म्यं। तर्हि पदपदार्थयोर्मध्ये यत् तादात्म्यं तच्च तादात्म्यं भगवान् सूत्रकारः अपि पाणिनिरपि अभिप्रैति। भगवान् पाणिनिः वृद्धिरादैः सूत्रे वृद्धि आदैच इति अनयोः पदपदार्थयोर्मध्ये तादात्म्यम् अङ्गीकरोति भगवान् पाणिनिः। भगवान् पाणिनिः कथयति तादात्म्यसम्बन्धेन आदैच रूपे अर्थे वृद्धिः साधु। तर्हि तादात्म्यसम्बन्धेन आदैच रूपे अर्थे वृद्धिपदं वृद्धिः साधु, वृद्धिपदं साधु। यदि एवं तावत् संकेतयति भगवान् पाणिनिः तर्हि अवश्यं आदैच पदार्थस्य आदैच पदार्थेन साकं वा वृद्धिपदस्य तादात्म्यं सम्बन्धः। अतएव नागेशभट्टेनापि शेखरग्रन्थे वृद्धिरादैः सूत्रे तादात्म्य विषये बहुधा तावत् अनेन प्रपञ्चितः, बहुधा व्याख्यातं तादात्म्य विषये। न हि रामः इत्युक्ते इत्यादि सर्वं शेखरग्रन्थे तैः निरूपितं। तर्हि नागेशः अपि उद्योतटीकायां पदपदार्थयोर्सम्बन्धः तादात्म्यमिति अङ्गीकरोति उद्योतटीकायां। किन्तु यदा मञ्जूषायां गच्छति नागेशः तदा अन्यत् किमपि प्रतिपादयति। तर्हि अनयोः ग्रन्थयोः सामञ्जस्यं कथं स्थापयितुं शक्यते। मञ्जूषायां यदा आगच्छति तदा कथयति तादात्म्यं शक्तिग्राहकं वर्तते, नेयं शक्तिः। किन्तु उद्योतटीकायां कथयति पद सिद्धे शब्दार्थ संबंध विवेचनावसरे पदस्य पदार्थेन साकं अत्यन्तम् अविश्लेषितः कश्चित् सम्बन्धः तच्च तादात्म्यं तद् सा एव शक्तिः, तदेव शक्तिरिति। ये नागेशस्य उक्तिः। तर्हि यत् तादात्म्यं नागेशेन अङ्गीकृतं तच्च तादात्म्यं नैयायिकाभिमतं तादात्म्यं नास्ति। यत् यादृशं तादात्म्यं नैयायिकः मनुते तादृशं तादात्म्यं शाब्दिकः नैव मनुते। नैयायिकः कथयति अभेदस्तादात्म्यं। व्युत्पत्तिवादे नीलो घटः इति वाक्यस्य वाक्यार्थ निरूपण प्रसंगे नैयायिकस्तावत् अभेदस्तादात्म्यं नीलो घटः नीलतादात्म्यवान् घटः नीलविशिष्टो घटः वैशिष्ट्यं च तादात्म्येन स च स्ववृत्तीय साधारणो धर्मः। एवं रीत्या तच्च तत्तद् व्यक्तित्व रूपः। एवं रीत्या गदाधर भट्टाचार्यः तादात्म्यस्य यादृशं स्वरूपं निरूपयति तादृशं स्वरूपं शाब्दिकः नैव मनुते। शाब्दिकः कथयति मदीयं तादात्म्यं त्वत्तादात्म्यापेक्षया भिन्नं वर्तते। तर्हि अस्माकं तादात्म्यं किम्? अस्माकं तादात्म्यं तद् भिन्नत्वे सति अभेदेन प्रतीयमानत्वम् इति अस्माकं तादात्म्यम्। अस्माकं तादात्म्यं भेदाभेद घटितं वर्तते। भेदाभेद घटितं यच्च तादात्म्यं तदेव तादात्म्यं सम्बन्धः पदपदार्थयोर् सम्बन्धे सम्बन्धपदेन किं ग्राह्यं? तर्हि नागेशः कथयति तादात्म्यं ग्राह्यं। तर्हि पदपदार्थयोर् सम्बन्धः तादात्म्यम्। अतएव वृद्धिरादैः सूत्रस्थं भाष्यं संगच्छते। तर्हि तद्भिन्नत्वे सति अभेदेन प्रतीयमानत्वं तादात्म्यं यच्च तादात्म्यं नागेशेन उद्योतटीकायाम् अङ्गीकृतं भिन्नत्वे सति
पदार्थस्य पदेन साकं पदस्य पदार्थेन साकं भेदः, किंतु अभेदः आरोपितः, भेदः वास्तविकः। तर्हि तद् भिन्नत्वे सति अभेदेन प्रतीयमानता वर्तते। प्रतीतिः प्रतीयमानता तावत् अभेदः, अभेदः प्रतीयमानः वर्तते, वास्तविकः नास्ति। अतः अभेदः तावत् प्रतीयमानः। तर्हि प्रतीयमान अभेद विशिष्टः अभेद भेद उभय विशिष्टम् इदं तादात्म्यं वर्तते। एतद्रीत्या नागेशः उद्योतटीकायां पदपदार्थयोः सम्बन्धः तादात्म्यं सा एव शक्तिः सा एव वृत्तिः इति तैः निगदितं। किन्तु मंजूषायां यदा नागेशः आगच्छति, यदा वृत्तिस्वरूपनिरूपणप्रसङ्गे वृत्तेः तावत् वृत्तिज्ञानं शाब्दबोधं प्रति कारणम् एतस्मिन् विषये यदा निरूपयितुम् इच्छति, तदा सर्वप्रथमं नागेशः तावत् प्रतिजानीते, कथयति, प्रतिज्ञानं करोति। नागेशः कथयति तद्धर्मावच्छिन्न विषयक शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मावच्छिन्न निरूपित वृत्तिविशिष्टं ज्ञानं हेतु। तर्हि अत्र वृत्तिविशिष्टज्ञानं हेतु, वृत्तिविशिष्टं ज्ञानं स्वविषयकोद्बुद्ध संस्कार सामानाधिकरण स्वाश्रय पद विषयकत्व एतद् उभय संबंधेन वृत्ति विशिष्टं यद् ज्ञानं भवति तदेव ज्ञानं बोधं प्रति तत्तदर्थ विषयकं बोधं प्रति कारणं वर्तते। तर्हि विषयतया वृत्तेरपि कारणत्वम् आगतं वर्तते। वृत्ति ज्ञानं वृत्ति विशिष्टं ज्ञानमिति कारणं, तर्हि वृत्तेरपि कारणत्वम् आगतं विषयविधया। तर्हि अवश्यं यदि वृत्तेः कारणत्वम् आगतं तर्हि वृत्तेः यदि लक्षणं प्रसिद्धं तदा तस्याः भेदाः निरूपणीयाः। अतएव नागेशः वृत्तेः सामान्य स्वरूपं नैव निरूपितं नागेशेन अत्यन्तं प्रसिद्धत्वात् एवञ्च तत्र भेदं निरूपयति वृत्तिस्त्रिधा शक्तिः लक्षण व्यञ्जनाय। तर्हि लक्षण विषये प्राचीनैः न किमपि उक्तं। प्राचीनास्तावत् दीक्षितप्रभृतयः कैयटाः अन्ये ये केचन आचार्याः बभूवुः ते आचार्याः लक्षणां विषये न किमपि उक्तवन्तः। अतएव वैयाकरणभूषणसारग्रन्थं यदा वयं पठामः तर्हि तद्भूषणग्रन्थे अन्तिमं प्रकरणं स्फोटप्रकरणात् पूर्वं यत् शक्तिप्रकरणमस्ति तर्हि केवलं शक्तिप्रकरणं भूषणसारग्रन्थकारैः प्रकरणं तावत् लिखितं, लक्षणाप्रकरणं व्यञ्जनाप्रकरणं तैः न निगदितं। तर्हि व्यञ्जना तो अस्माभिः यतोहि स्फोटव्यञ्जकः ध्वनिः स्फोटः व्यङ्ग्यः, अतः व्यञ्जना अस्माभिः अवश्यम् अभ्युपेया, किन्तु लक्षणाविषये लक्षणप्रकरणविषये न किमपि तत्र प्राचीनैः उच्यते। किन्तु नागेशः अन्यविधया लक्षणायाः स्वरूपं किंच लक्षणायाः प्रकरणं वृत्तिभेदे लक्षणायाः स्थानं नागेशेन दत्तम्। अतः शक्तिः लक्षणा व्यञ्जना। तर्हि शक्तिः लक्षणा व्यञ्जना इत्यस्मिन् विषये शक्तिः अत्र का वर्तते? यतोहि शाब्दिकानां मते शक्तिः का, तत्रापि प्राचीनशाब्दिकानां मते पुनश्च नव्यानां मते शक्तिः का वर्तते? यतोहि शक्तिविषये आलंकारिकाः वदन्ति शक्ति इत्यस्य स्थाने अभिधा इति। साक्षात् संकेतितम् अर्थम् अभिधत्ते या सा अभिधा इति काव्यप्रकाशे आगतं। तर्हि सांकेतिकं सद्यः संकेत विषयीभूतम् अर्थं यया आगच्छति सा एव अभिधा वृत्तिः। तर्हि यस्य नाम अस्माभिः शक्तिः दीयते तर्हि आलंकारकैः तस्य नाम अभिधा इत्युच्यते। नैयायिकैः यस्य शक्ति यस्याः नाम शक्तिः अस्माभिरुच्यते तस्याः विषये नैयायिकाः वदन्ति ईश्वरेच्छा इति। नैयायिकाः कथयन्ति पदपदार्थयोर्मध्ये ईश्वरेच्छैव शक्तिः अस्माभिरुच्यते। प्राचीनवैयाकरणानां मते पदपदार्थयोर्मध्ये सम्बन्धः शक्तिः स च सम्बन्धः बोधजनकत्वरूपः इति प्राचीनाः। बोधजनकता शक्तिः। नव्यास्तु नागेशस्तु तादात्म्येन गृहीतः कश्चित् सम्बन्धान्तरं शक्तिः स च वाच्यवाचकभावः। तर्हि नागेशः पदपदार्थयोर्मध्ये वाच्यवाचकभावरूपां शक्तिमङ्गीकरोति। कैयटप्रभृतयः प्राचीनाः
पदपदार्थयोर्मध्ये बोधजनकतां शक्तिम् अङ्गीकुर्वन्ति, पदपदार्थयोर्मध्ये ईश्वरेच्छां शक्तिम् अङ्गीकुर्वन्ति, पदपदार्थयोर्मध्ये तादात्म्यं शक्तिम् अङ्गीकुर्वन्ति। तर्हि एवं क्रमेण अनेके आचार्याः, अनेके दार्शनिकाः वैयाकरणेष्वपि अनेके वैयाकरणाः भिन्न भिन्न व्युत्पत्ति मतां वैयाकरणां, भिन्न भिन्न वासनावतां वैयाकरणानां व्युत्पत्तिरपि भिन्ना भिन्ना वर्तते, संस्कारः भिन्नः भिन्नः वर्तते। तर्हि सर्वप्रथमं नैयायिकैः यद्मध्ये अस्मात् शब्दात् अयमर्थो बोधव्यः, इदं पदम् अमुमर्थं बोधयतु वा, एवं भूता या ईश्वरेच्छा सा एव शक्तिः इति नैयायिकानां सिद्धान्तः। किन्तु अमुम सिद्धान्तं न तावद् वयं शक्नुमः। कारणं किमस्ति? अधिकं नैव तत्र वदामि, यतोहि ईश्वरेच्छा विषये यदि अस्माभिरुच्यते समयः तत्र गमिष्यति। तर्हि ईश्वरेच्छायाः केवलं स्वरूपमहम् उक्त्वा तदनन्तरम् अस्माकं किं मतं तत्र अहं वदामि। तर्हि ईश्वरेच्छायाः यत् स्वरूपं नैयायिकैरुच्यते अस्मात् शब्दात् अयम् अर्थः बोधव्यः इति। तर्हि अस्मात् शब्दात्, अस्मात् अत्र इदं शब्दः वर्तते, तदनन्तरं पंचमी विभक्तिः, शब्दात् शब्दात् पंचमी विभक्तिः। तर्हि अस्मात् शब्दात् अनयोः मध्ये अभेदान्वयः, इदमा भिन्नः कश्चित् शब्दः, इदम पदार्थ अभिन्नः शब्दः। तर्हि अस्मात् शब्दात् इत्यत्र अस्मात् इत्यस्य शब्दात् इत्यनेन साकम् अभेदान्वयः, यतोहि समान विभक्त्यन्तेन पदेन उपस्थापितानां पदार्थानां परस्परम् अभेदान्वयः, अतः इदमा भिन्न यः शब्दः। तर्हि शब्दात् इत्यत्र या पंचमी वर्तते तत्र नैयायिकः कथयति शब्दात् शब्दोत्तर शब्दपदात् शब्दोत्तरा जायमाना या विभक्तिः पंचमी विभक्तिः गस विभक्तिः तस्याः अर्थः जन्यत्वम्। पंचम्याः विभक्तेरर्थः अत्र जन्यत्वम् इति नैयायिकैरुच्यते। यदि वैयाकरणाः एवं पृच्छन्ति चेत् या वैयाकरणैः नैयायिकाः प्रष्टव्याः यत् जन्यत्व रूपे अर्थे पंचमी विधायकं सूत्रं ब्रूहि, जन्यत्व रूपे अर्थे पंचमी आगच्छति तत् विधायकं सूत्रं ब्रूहि, तदा मन्येहं न कश्चित् एवं भूतः नैयायिकः यत् जन्यत्वे पंचमी आगता तत् जन्यत्व रूपे अर्थे पंचमी विधायकं सूत्रम् अस्ति न वा न वक्तुं कोऽपि शक्नोति। अतः केवलं परिष्कार प्रसंगे तैरुच्यते अत्र जन्यत्वं पंचम्यर्थः। यदि जन्यत्वं पंचम्यर्थः तर्हि पंचम्यर्थ प्रत्यार्थे जन्यत्वे इदमा भिन्नः यः शब्दः तस्य पंचमी विभक्तेः या प्रकृतिः तस्य प्रकृत्यर्थस्य प्रत्यार्थे जन्यत्वे केन संबंधेन अन्वयः, तदा कथयति निरूपितत्वेन अन्वयः। इदमा भिन्न शब्द निरूपिता या जन्यता, शब्द निरूपिता जन्यता न भवति, जन्यता तो जनकता निरूपिता भवति। अतः एवं वक्तव्यम इदमा भिन्न शब्दनिष्ठ जनकता निरूपित या जन्यता तादृश जन्यतावद बोध विषयतावान अर्थ बोध विषयी भूतः अर्थ एवं भूतः अस्मात् शब्दात् अयम अर्थ बोधव्या इत्यर्थः आगच्छति। तर्हि एवं भूतः यः ईश्वरेच्छा संकेतः या ईश्वरेच्छा वर्तते पदपदार्थयोर्मध्ये सः संसर्गः इदानीं जनकता घटिता जाता। यतोहि अयं संसर्गः कः संसर्गः इदमा भिन्न शब्दनिष्ठ जनकता निरूपित जन्यतावत् बोध विषयतावान अर्थ एवं भूतः संसर्गः कः संसर्गः पदपदार्थयोर्मध्ये। तर्हि अयं संसर्गः इदमा भिन्न शब्दनिष्ठ जनकता निरूपित जन्यतावान बोध विषय जन्यता वद्बोध विषयतावान अर्थः अत्र अयं संसर्गः ईश्वरेच्छा रूपः संसर्गः जनकता घटिता। यदि जनकता घटिता अयं संसर्गः तर्हि अर्थ विषयक बोधं प्रति शब्दः कारणं भवति। यदि शब्दः न श्रूयते उच्चरितः शब्दः कारणं भवति, उच्चरितः शब्दः एव अर्थ प्रत्यायकः इति भाष्य प्रामाण्यात्। तर्हि उच्चारण विषयीभूतः शब्दः अर्थ प्रत्यायनं प्रति अर्थ विषयकं बोधं प्रति कारणं भवति। कारणं किं भवति? जनकं। मया पूर्वमेव उक्तं कार्येण साकं कारणस्य
सम्बन्धः नास्ति तदा कारणं तत्कारणं कार्यम् उत्पादयितुं नैव क्षमते। यदि किमपि कारणं कार्येण असम्बद्धं वर्तते तर्हि तत्कारणं तं कारणम् उत्पादयितुं नैव तावद् क्षमते। अतः अवश्यं कार्येण साकं कारणस्य सम्बन्धः अवश्यम् अपेक्षितः। तर्हि अर्थविषयकं बोधं प्रति उच्चरितस्य शब्दस्य यदि कारणत्वं तर्हि अर्थविषयकबोधः कार्यं शब्दः कारणम् अवश्यं तावत् कश्चन सम्बन्धः अत्र कल्पनीयः। स च सम्बन्धः कः? वृत्तिः। वृत्तिसम्बन्धेन वृत्तिसंसर्गेण उच्चरितः शब्दः अर्थप्रत्यायने कारणम्। यदि उच्चरितः शब्दः वृत्तिसम्बन्धेन कारणं तर्हि वृत्तिः का? इदमाभिन्न शब्दनिष्ठ जनकता विरुद्धजन्यता। तर्हि जनकता घटितः सम्बन्धः सम्बन्धः अपि अवच्छेदकः भवति। यदि अस्माभिरुच्यते कारणतावच्छेदकं अवच्छेदकः संसर्गः कः? यथा पर्वतो बह्निमान् धूमादित्यादौ साध्यतावच्छेदकसम्बन्धः कः? तदा भवद्भिरुच्यते संयोगः। तर्हि साध्यतावच्छेदक साध्यं येन सम्बन्धेन अधिकरणे तिष्ठति, पर्वते तिष्ठति, पक्षे तिष्ठति, स एव संसर्गः साध्यतावच्छेदकः। हेतुः येन सम्बन्धेन पक्षे तिष्ठति सः संसर्गः हेतुतावच्छेदकः। तथैव अर्थविषयकः बोधः येन सम्बन्धेन भवति येन यस्मात् कारणात् सः सम्बन्धः कारणतावच्छेदकः। कारणता च जनकता। शब्दनिष्ठा या कारणता, कारणतायाः अर्थः जनकता। तर्हि शब्दनिष्ठा जनकता, जनकतायाः उच्छेदकं किं? जनकता। सम्बन्धः जनकता घटितः तर्हि जनकतायाः अवच्छेदकः जनकता। यदि स्वस्य स्वावच्छेदकः भवति तदा आत्माश्रयदोषः। अतः अत्र स्वस्य स्वावच्छेदकत्वेन जनकता घटितः संसर्गः यः ईश्वरेच्छारूपः सः नैव अङ्गीकर्तव्यः इति आदौ वैयाकरणः शाब्दिकः आदौ कथयति। अतएव ईश्वरेच्छा नास्माभिः अभ्युपेया इति तावद् खण्डनं मंजूषायां नागेशभट्टेन कृतम् ईश्वरेच्छाया। केवलं संक्षेपेण मया एकमेव दूषणम् उपस्थापितम् आत्माश्रयदोषः। यतो हि जनकतायाः अवच्छेदिका जनकता जनकतावच्छेदकं जनकता। अतः स्वस्य स्वावच्छेदकत्वेन आत्माश्रयः। अतः इदम् अयं संसर्गः पदपदार्थयोः ईश्वरेच्छारूपः संसर्गः आत्माश्रयदोषग्रस्तः अतएव समीचीनः नास्ति। किंतु इदानीं यदि ईश्वरेच्छा आत्माश्रय दोष दूषितेन दूषितं वर्तते, आत्माश्रय दोषेन दूषिता ईश्वरेच्छा, तर्हि नैव पदपदार्थयोः सम्बन्धत्वेन स्वीकार्य। तर्हि किमस्ति पदपदार्थयोः संसर्गः कः अस्ति? या शक्तिः स्यात् तदा प्राचीनाः आगच्छन्ति। प्राचीनेषु इदानीं न तावद् तादात्म्यवादिनः, प्राचीनेषु केवलम् अत्र आगच्छन्ति भट्टोजीदीक्षितः, एवञ्च तत्र कैयटः, एवञ्च तन्मते भर्तृहरिः। एते प्राचीनाः आगच्छन्ति। अत्र कथयन्ति बोधजनकता शक्तिः। बोधजनकता शक्तिः कयोर्मध्ये? शब्दार्थयोर्मध्ये, पदपदार्थयोर्मध्ये बोधजनकता शक्तिः। यदि बोधजनकता शक्तिः तर्हि बोधजनकता सम्बन्धेन अर्थविषयकं बोधं प्रति शब्दः कारणं। तर्हि इयमपि जनकता घटिता, सम्बन्धः जनकता घटितः, जनकता अवच्छेदकम् अत्रापि जनकता। प्राचीनमतेपि स एव दोषः, या दोषः नैयायिकमते। किन्तु नागेशः प्राचीनमतं यदा खण्डयितुम् आरभते तदा न केवलम् आत्माश्रयदोषं ददाति प्राचीनेभ्यः, अपि तु अपरमपि दूषणं ददाति। तच्च दूषणं किं? नागेशः कथयति जनकता बोधजनकता शक्तिः इति वक्तुम् अशक्यं। कथं? सम्बन्धः स एव भवति। सम्बन्धो हि सम्बन्धिभ्यां भिन्नः, दुष्टः विशिष्टबुद्धिनियामकः इति सम्बन्धस्य लक्षणं। सम्बन्धस्य लक्षणं सम्बन्धिभ्यां भिन्नः भवति, दुष्टः द्वयोः तिष्ठति, एवञ्च तेन सम्बन्धेन विशिष्टबुद्धिः आगच्छति। यथा घटवद्भूतलं। घटवद्भूतलम् इत्यत्र घटभूतलयोर्मध्ये संयोगः। अयं संयोगः सम्बन्धी यः घटः भूतलञ्च तयोर्भिन्नः, एवञ्च द्वयोः समवायसम्बन्धेन तिष्ठति।
भूतलेपि संयोगः तिष्ठति समवायेन घटेपि तिष्ठति। अतः संयोगः दुष्टः एवं संबंधिभ्यां भिन्नः एवं च घटवद भूतलम इत्यत्र घट विशिष्टम भूतलम भूतल विशिष्टश्च घटः एवं भूताया विशिष्टा बुद्धि तस्याः बुद्धेः नियामकः एवं संसर्गः अतएव घटवद भूतलम भूतले घटः इत्यादौ सर्वत्र संयोगः विशिष्ट बुद्धि नियामकत्वेन संबंधिद्वय भिन्नत्वेन दुष्टत्वेन अयं संबंधः यथा तथैव किं बोधजनकता एतादृशी वर्तते। यतो हि पदपदार्थयोः यथा पदमस्माभिः गृहीतम् अत्यन्तं प्रसिद्धं घटः घटेन जायमानः पदार्थः घटत्वविशिष्टं द्रव्यं कम्बुग्रीवादिमत् पदार्थः घटत्वविशिष्टः एवं भूतः पदार्थः घटेन जायते। तर्हि पदार्थेन साकं घटस्य प्राचीनानां मते प्राचीनवैयाकरणानां मते बोधजनकता शक्तिः बोधजनकता एव शक्तिः पदपदार्थयोः सम्बन्धः। तर्हि अयं सम्बन्धः सम्बन्धिभ्यां भिन्नः घटाद् भिन्नः पदार्थाद् भिन्नः किन्तु दुष्टः द्वयोः किं तिष्ठति द्वयोः अर्थे कम्बुग्रीवादिवद् व्यक्ति पदार्थे किंच घट शब्दे बोधजनकता तिष्ठति तदा बोधजनकता स्वरूप संबंधेन घट शब्दे तिष्ठति किंतु अर्थे निरूपकता संबंधेन तिष्ठति। निरूपकता वृत्तितायाः नियामकः संसर्गः नास्ति। अतः वृत्तिता अनियामकेन संबंधेन पदार्थे बोधजनकतायाः सत्त्वेन बोधजनकता दुष्टा नास्ति। अतः नागेशः कथयति प्राचीनाभिमताया बोधजनकता शक्तिः सास्माभिः त्यज्यते दुष्टत्वाभावात् इति रीत्या बोधजनकतां शक्तिं खण्डयित्वा ईश्वरेच्छाञ्च खण्डयित्वा अग्रे स्वयमेव नागेशः कथयति तस्मात् सम्बन्धान्तरं शक्तिः स च वाच्यवाचक भावः। एतत् रीत्या नागेशः विचारयति। अद्य समयः इदानीं 4:15 मन्येऽहं जातम्। अग्रे बहु वक्तव्यमस्ति किन्तु समयः अल्पीयान् भवन्तः सर्वेपि धन्यवादार्हाः। अहम् अग्रे नैव गच्छामि यतो हि 5:15 पुनः संस्कृतशौर्यमिति आमुखपटले समासस्य व्याख्यानं भविष्यति। पुनः 7:00तः 8:00 लघुशब्देन्दुशेखरस्य कारकप्रकरणस्य व्याख्यानं। तर्हि अग्रे बहु व्याख्यानं वर्तते। अत्र 3:00तः 4:00 यावत् 1 होरापर्यन्तं वृत्तेः सामान्यपरिचयं तावद् अहम् उपस्थापितवान्। भवन्तः सर्वेपि धन्यवादार्हाः सन्ति यतो हि अत्र साहाय्यं कृतवन्तः। यदि भवन्तः अस्मिन् पटले नागच्छेयुश्चेत् तदा अहं कथं वदिष्यामि यतो हि सर्वान् दृष्ट्वैव अहं किमपि वक्तुं शक्नोमि। यदि कश्चित् न शृणोति तदा व्याख्यानं कथनं सर्वथा निरर्थकं भवति। अतः सर्वेभ्यः अहं धन्यवादं वितरामि। किञ्च शिवानन्दशुक्लमहाभागा येषां तावद् निर्देशः निवेदनमासीत् यस्य निवेदनं श्रुत्वा अहम् अस्मिन् आमुखपटले समुपस्थितोऽस्मि तान् प्रत्यहं तावद् आधमरण्यं विज्ञापयामि। ते सर्वे सोऽपि धन्यवादार्हः। अहं तेभ्यः धन्यवादं वितरामि। एवञ्च पुनः भवतां सर्वेषाम् अभिनन्दनं स्वागतम्। अत्रैव अहं विरमामि। धन्यवादार्हः।